श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः। दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोवतु। दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोवतु। शरणागत दीनार्थ परित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोवतु। सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोवतु। ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोवतु। शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोवतु। सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोवतु। जन्मसंसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोवतु। जयलाभयशक्काम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सकृती भवेत्। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः। दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोवतु। दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोवतु। शरणागत दीनार्थ परित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोवतु। सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोवतु। ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोवतु। शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोवतु। सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोवतु। जन्मसंसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोवतु। जयलाभयशक्काम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सकृती भवेत्। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः। दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोवतु। दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोवतु। शरणागत दीनार्थ परित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोवतु। सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोवतु। ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोवतु। शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोवतु। सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोवतु। जन्मसंसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोवतु। जयलाभयशक्काम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सकृती भवेत्। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीपादवल्लभ नरसिंह सरस्वती
श्रीगुरुदत्तात्रेयाय नमः। दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोवतु। लीलबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोवतु। शरणागतदीनार्थ परित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोवतु। सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोवतु। ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोवतु। शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोवतु। सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोवतु। जन्मसंसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोवतु। जयलाभयशक्काम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सकृती भवेत्। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः। दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोवतु। लीलबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोवतु। शरणागतदीनार्थ परित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोवतु। सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोवतु। ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोवतु। शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोवतु। सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोवतु। जन्मसंसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोवतु। जयलाभयशक्काम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सकृती भवेत्। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः। दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोवतु। लीलबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोवतु। शरणागतदीनार्थ परित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोवतु। सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोवतु। ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोवतु। शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोवतु। सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोवतु। जन्मसंसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोवतु। जयलाभयशक्काम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सकृती भवेत्। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः। दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम्
प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोवतु दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोवतु शरणागतदीनार्थ परित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोवतु सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोवतु जन्मसंसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोवतु जयलाभयशक्काम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सकृतीभवेत् श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोवतु दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोवतु शरणागतदीनार्थ परित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोवतु सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोवतु जन्मसंसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोवतु जयलाभयशक्काम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सकृतीभवेत् श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोवतु दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोवतु शरणागतदीनार्थ परित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोवतु सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोवतु जन्मसंसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोवतु जयलाभयशक्काम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सकृतीभवेत् श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः।